अभिवादे अहमस्मै नारायणदत्तमिश्रः अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखाः वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी संयुक्त राज्य अमेरिका देशे उक्तवान् ग्लोबल साउथ इत्येतदर्थं दृढोद्घोषकत्वेन जायमानः भारतदेशः अस्माकम् उद्घोषम् अधुना अखिलमपि विश्वं शृणोति। न्यूयॉर्क नगरे प्रवासी भारतीयान् सम्बोधितवान् नरेन्द्र मोदी। तत्र सः उक्तवान् भारतं विश्व समृद्धिवर्धनार्थं सहयोगार्थं च सर्वदैव तत्परम्। प्रधानमन्त्री नरेन्द्र मोदी न्यूयॉर्क नगरे संयुक्त राज्य अमेरिका देशस्य शीर्ष प्रविधि समवायानां मुख्य कार्यपालकाधिकारिभिः सह उपवेशनं कृतवान्। AI, क्वांटम कंप्यूटिंग, सेमीकंडक्टर इत्येतेषु विषयेषु अभवत् तत्र चर्चा। प्रधानमन्त्री मोदी नेपाल, कुवैत, पैलेस्टाइन इत्येतेषां देशानां राष्ट्राध्यक्षैः सह द्विपक्षीयोपवेशनं विहितवान्। जम्मू-कश्मीर-क्षेत्रे विधानसभा निर्वाचनस्य द्वितीयचरणाय अद्य समाप्तः भवेत् निर्वाचनप्रचारः। भाजपा, नेशनल कॉन्फ्रेंस, PDP इत्येतेषां दलानां प्रचारः प्रवर्तमानः। कांग्रेस इत्येतस्य दलस्य नेता राहुल गान्धी पुंछ श्रीनगरयोः कुर्यात् मार्गप्रचारपरां यात्राम्। आयुष्मान भारत प्रधानमंत्री जन आरोग्य योजना इत्येतस्याः 6 वर्षाणि पूर्णतां गतानि। 55 कोटि संख्याकेभ्यः लाभार्थिभ्यः 5 लक्ष रूप्यकात्मिक्याः स्वास्थ्य सेवायाः अस्ति लक्ष्यम्। अनतिचिरमेव प्रशासनेन 70 वर्षाधिकेभ्यः सर्ववृद्धजनेभ्यः उद्घोषितः अस्ति योजनायाः लाभम्। NPP इत्येतस्य दलस्य नेता अनुराग कुमारा दिसानायके इत्यसौ अद्य स्वीकुर्यात् श्रीलङ्कादेशस्य राष्ट्रपतित्वेन शपथम्। दिसानायके इत्यसौ भवेत् देशस्य नवमक्रमिकः राष्ट्रपतिः। निर्वाचने विजयम् आलक्ष्य मोदी दिसानायके इत्येतं वर्धापितवान्। अथ क्रीडावार्तासु चेस ओलम्पियाड इत्यत्र प्रथितायां शत्रुञ्जय क्रीडा प्रतियोगितायां भारतेन स्वर्णपदकद्वयं विजित्य सृष्टा अभिनवा ऐतिहासिकी कीर्तिः। 97 वर्षेभ्यः परं प्रथमवारं भारतीयाभ्यां पुरुष-महिलादलाभ्यां स्वस्वमुक्ते प्रवर्गे विजितं स्वर्णपदकम्। प्रधानमन्त्री मोदी अभूतपूर्वं विजयम् एतमालक्ष्य सर्वान् क्रीडकान् वर्धापितवान्। प्रधानमंत्री नरेन्द्र मोदी न्यूयॉर्क नगरे होल्टेक इंटरनेशनल इत्यस्य संस्थापकेन अथ मुख्य कार्यपालकाधिकारिणा डॉक्टर कृष्ण सिंह इत्येतेन सह सम्मेलनम् अकरोत्। होल्टेक इत्यस्य भारते विनिर्माणसंवर्धनस्य योजना अस्ति। परमाणु ऊर्जा क्षेत्रे अपि सहयोगसंवर्धनार्थं वस्तुतः द्वयोः मध्ये संभावनाविषये विशेषतः चर्चा जाता। ध्यातव्यमस्ति यत् प्रधानमन्त्री नरेन्द्र मोदी अधुनैव न्यूयॉर्क इत्यत्र होल्टेक इंटरनेशनल इत्यस्य संस्थापकेन यस्य नाम वर्तते डॉक्टर कृष्ण सिंहः तेन सह सम्मेलनं विहितवान् अस्ति। वस्तुतः होल्टेक इत्यस्य समवायस्य विनिर्माणक्षेत्रे योजना अस्ति तथा परमाणु ऊर्जाक्षेत्रे अपि सहयोगसंवर्धनाय भारतेन सह विशेषतः योजना अस्ति। यस्याः तत्र योजनायाः अनुपालनं झटिति स्यात् प्रधानमन्त्रिणा सह सम्मेलनात् परम् एवं तावत् विश्वस्यते। अस्माभिः विज्ञापितं यत् होल्टेक इंटरनेशनल इत्यस्य संस्थापकेन मुख्य कार्यपालकाधिकारिणा डॉक्टर कृष्ण सिंह इत्येतेन सह प्रधानमन्त्रिणः मेलनं जातमस्ति। हिन्द्याम् एतस्य अहम् अनुवादं प्रस्तौमि। होल्टेक की भारत में विनिर्माण बढ़ाने की योजना है और परमाणु ऊर्जा के क्षेत्र में सहयोग बढ़ाने की
जो संभावनाएं हैं उस पर उन दोनों के बीच आज मीटिंग हुई, विशेष चर्चा हुई, जैसा कि आप इस विजुअल के द्वारा आप देख रहे हैं। तावत् प्रधानमंत्री नरेंद्र मोदी संयुक्त राज्य अमेरिकीये प्रवासे अस्ति इति अवधातव्यमेव सर्वैः। यत्र असौ न्यूयॉर्क नगरे प्रभृति जगतः मुख्य कार्यपालकाधिकारिभिः सह अनुष्ठिते समुपवेशने प्रतिभागं वहितवान्। प्रधानमंत्री AI, क्वांटम कंप्यूटिंग इत्यादिभिः अत्याधुनिक प्रविधिभिः सह संयुतान् शीर्ष समवाय प्रमुखान् अपि अमिलत्। प्रधानमन्त्रिणा तावत् भारते निवेश संभावनादि विषयमभिलक्ष्य ते शीर्ष समवायाः समामन्त्रिताः। तेन उक्तं यत् मेड इन इंडिया अर्थात् अधिभारतं निर्माणस्य अथ च आत्मनिर्भर भारतस्य यात्रायां भवन्तः सर्वे सहभागिनः भवितुम् अर्हन्ति इति। तत्र न्यूयॉर्क नगरे एव प्रधानमंत्री नरेंद्र मोदी नेपालदेशस्य प्रधानमन्त्रिणा KP शर्मा ओली इत्येतेन सह द्विपक्षीयं मेलनम् अनुष्ठितवान्। नेतृभ्यां तावत् परस्परं सम्बन्धविषयं समेत्य वैश्विकेषु क्षेत्रीयेषु च प्रकरणेषु चर्चा जाता। तत्रैव प्रधानमंत्री नरेंद्र मोदी कुवैत देशस्य क्राउन प्रिंस इति पदासीनेन सबा अल खालिद अल सबाह इत्येतेन सह द्विपक्षीयं मेलनं कृतवान्। प्रधानमंत्री मोदी पैलेस्टाइन देशस्य राष्ट्रपतिना महमूद अब्बास इत्येतेन सह अपि द्विपक्षीय मेलनं समाचरितवान्। प्रधानमंत्री नरेंद्र मोदी न्यूयॉर्क नगरस्य नासेउ कॉलेजियम इत्यत्र प्रवासी भारतीयान् भारतवंशीयान् च सम्बोधयन् भारतं विकसित राष्ट्रं निर्मातुं पुष्प इत्येतम् अक्षरसंहति समन्वितं मन्त्रं न्यरूपयत्। तेन उक्तं यत् पुष्पान्तर्वर्ति पञ्चस्तम्भाः सम्मिल्य विकसित भारतं निर्मास्यन्ति इति। स्वीये सम्बोधने प्रधानमन्त्रिणा प्रतिपादितं यत् प्रवासी भारतीयाः सर्वदैव देशस्य सर्वतः अग्रदूतत्वं भजन्ते इति। देशे जीवल्लोकतन्त्रं संकेतयन् प्रधानमन्त्री प्रोक्तवान् यत् अचिरादेव भारतेन जगति सर्वतः बृहत्तमं मतदानम् अनुष्ठितमस्ति इति। प्रधानमन्त्रिणः संयुक्त राज्य अमेरिकीय प्रवासेन जगति विविधस्तरेषु भारतस्य प्रतिष्ठा अभिवर्धिता परिलक्ष्यमाणा अस्ति। विदेश मन्त्रालयेन तावत् प्रधानमन्त्रिणः मोदिनः संयुक्त राज्य अमेरिकादेशीय प्रवासस्य उपलब्धयः संसूचिताः। एतस्मिन् क्रमे मन्त्रालयेन उक्तं यत् बहुपक्षीयोपवेशनेषु प्रधानमन्त्री मोदी हिन्द प्रशान्त क्षेत्रे विभिन्न सहभागिताभिः सह विकासपराय सहयोगाय सम्पर्क संवर्धनाय च भारतस्य विशिष्टां दृष्टिं सर्वसमक्षं पुरस्कृतवान्। वस्तुतः क्वाड इत्येतस्य समूह विशेषस्य सदस्यदेशाः तावत् हिन्द प्रशान्त क्षेत्रे भारतस्य पदक्षेपं समर्थयन्तः अपि दृष्टिपथे समायान्ति। आयुष्मान भारत प्रधानमंत्री जन आरोग्य योजना इत्येतस्याः 6 वर्षाणि पूर्णतां गतानि सन्ति। प्रशासनेन तावत् 55 कोटिसंख्याकेभ्यः लाभार्थिभ्यः 5 लक्षरूप्यकात्मिक्याः स्वास्थ्यसेवायाः लक्ष्यं निर्धारितमस्ति। अनतिचिरमेव प्रशासनेन 70 वर्षाधिकेभ्यः सर्ववृद्धजनेभ्यः योजनायाः लाभः उद्घोषितः अस्ति इति सर्वैः ज्ञायते एव। रक्षामंत्री अथ भाजपा इत्येतस्य दलस्य वरिष्ठ नेता राजनाथ सिंहः जम्मूकश्मीर क्षेत्रस्य पुंछ इत्याख्ये स्थाने निर्वाचनपरां सभां सम्बोधितवान्। तत्र असौ सम्बोधनक्रमे विपक्षिदलानि भृशं भर्त्सितवान्। असौ उक्तवान् यत् विरोधिदलानि 77-300तमस्य अनुच्छेदस्य प्रत्यावर्तनाय कथयन्ति, परं तथा कर्तुम् अधिकारः केन्द्रप्रशासनस्य पार्श्वे एव अस्ति। एतेन सह राजनाथ सिंहः तत्र संसूचितवान् यत् 63 वर्षेभ्यः पश्चात् लोकसभा निर्वाचने जम्मूकश्मीर क्षेत्रे प्रतिशतं 58तः अधिकम् अथ च लद्दाख इत्यत्र प्रतिशतं 82तः अधिकं मतदानं सञ्जातम् इति।
केन्द्रीय गृहमन्त्री अमितशाहः जम्मूकश्मीरक्षेत्रस्य नौशेरास्थले निर्वाचनपरां जनसभां सम्बोधितवान्। अमितशाहः तत्र सबलं प्रतिपादितवान् यत् 70+300तमः अनुच्छेदः न कथमपि प्रत्यावर्तितः भविष्यति इति। जम्मूकश्मीरक्षेत्रे तु सर्वदा एव अस्माकं त्रिवर्णमयध्वजः उत्तोलयिष्यते इत्यपि आसीत् तदीयं तत्र कथ्यम्। दशमक्रमिकस्य CPA इत्येतस्य राष्ट्रमण्डलसंसदीयसङ्घस्य भारतक्षेत्रस्य सम्मेलनम् अद्य प्रभृति नवदिल्ल्याम् आयोजितं भवेत्। द्विदिवसीयस्य एतस्य सम्मेलनस्य आध्यक्ष्यं लोकसभाया अध्यक्षः ओम बिड़ला इत्यसौ निभालयेत्। संसद्भवने आयोज्यमाने एतस्मिन् सम्मेलने तावत् राज्यानां संघशासितप्रदेशानां वा विधानमण्डलेभ्यः 46 पीठासीनाधिकारिणः, यत्र 4 सभापतयः, 25 अध्यक्षाः, 3 उपसभापतयः, 14 संख्याकाः च उपाध्यक्षाः सहभागितां कुर्युः। सम्मेलनात् पूर्वं CPA इण्डिया इत्येतस्य क्षेत्रस्य कार्यकारिसमितेः उपवेशनं भवेत्। एतस्य सम्मेलनस्य विषयः अस्ति सततसमावेशिविकासस्य प्राप्तये विधायिनिकायानां भूमिका इति। आन्ध्रप्रदेशस्य उपमुख्यमन्त्री पवनकल्याणः तिरुपतिमन्दिरस्थेषु प्रसादाभिधमोदकेषु परिलक्षिताम् अशुद्धिम् आलक्ष्य दुःखं प्रकटितवान्। अनवधानेन जातस्य एतस्य पापस्य प्रायश्चित्तनिमित्तम् 11 दिनात्मकम् उपवासम् अपि असौ उद्घोषितवान्। पवनकल्याणः श्रीदशावतार श्री वेङ्कटेश्वरस्वामी मन्दिरे सविधानं समर्चनं विधाय प्रायश्चित्तदीक्षां समारब्धवान्। NPP इत्येतस्य दलस्य नेता अनुराग कुमार दिसानायके इत्यसौ अद्य श्रीलङ्कादेशस्य राष्ट्रपतित्वेन शपथं स्वीकुर्यात्। दिसानायके इत्यसौ भवेत् देशस्य 9मक्रमिकः राष्ट्रपतिः। निर्वाचने विजयमालक्ष्य तावत् प्रधानमन्त्री नरेन्द्र मोदी अपि दिसानायके इत्येतं बहुशः वर्धापितवान्। चेस ओलम्पियाड इत्यत्र प्रथितायां शत्रुञ्जय क्रीडा प्रतियोगितायां भारतेन स्वर्णपदकद्वयं विजित्य अभिनवा ऐतिहासिकी च कीर्तिः सृष्टा अस्ति। 97 वर्षेभ्यः परं प्रथमवारं भारतीयाभ्यां पुरुष-महिलादलाभ्यां स्वमुक्ते प्रवर्गे विजितमस्ति एतत् स्वर्णपदकद्वयम्। प्रधानमन्त्री नरेन्द्र मोदी अभूतपूर्वं विजयमेतमालक्ष्य सर्वान् क्रीडकान् वर्धापितवान्। अतः भारत-बाङ्ग्लादेशयोः मिथः क्रीडितां प्रथमां निकषस्पर्धां भारतीयदलं सारल्यं विजितवत्। 15,500 धावनाङ्कानां लक्ष्यम् अनुसरता बाङ्ग्लादेशदलेन 34,200 धावनाङ्काः एव समर्जिताः। एवं भारतीयदलेन एतस्यां स्पर्धायां बाङ्ग्लादेशदलं 80,200 धावनाङ्कैः पराजितम्। स्पर्धायाः एतस्याः विशेषक्रीडकपुरस्कारं तु 100 धावनाङ्कसमर्जकः, विरोधिदलीयानां 6 क्रीडकानां बहिष्कर्ता च रविचन्द्रन अश्विन इत्यसौ संवृत्तः। तावत् एतेन प्रभुत्वपरेण विजयेन सहैव निकषद्वयान्वितायां शृङ्खलायाम् एकस्पर्धाजयपरम् अग्रत्वं भारतेन आसादितमस्ति। एतद्धि वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।